अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ताप्रसारणे। आदौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य लाओस देशं गच्छेत्। द्विदिनात्मके निजयात्रा प्रसंगे प्रधानमन्त्री मोदी तत्र एकविंशे भारत आसियान शिखर सम्मेलने अथ एकोनविंशे पूर्वैशिया शिखर सम्मेलने च सहभागितां समाचरेत्। जम्मू कश्मीर क्षेत्रे नवप्रशासन संघटनपराः प्रक्रियाः तीव्रीभूताः। नेशनल कॉन्फ्रेंस इति दलेन अद्य समाकारिता विधायकस्तरीया मन्त्रणा। तावत् नेशनल कॉन्फ्रेंस कांग्रेस नेतॄणां मध्ये अपि जायेत चर्चा। प्रथितस्य उद्योगपतेः रतन टाटा इत्येतस्य निधनेन देशे शोकलहरी। राजकीय सम्मानेन सह भवेत् अन्तिमसंस्कारः। तावत् पार्थिवशरीरस्य दर्शनं भवेत् प्रातः 10 वादनात् सायं 4 वादनं यावत्। अन्ताराष्ट्रीय वार्तासु ईरान देशमालक्ष्य इस्राएल देशस्य प्रत्युत्तरपरे आक्रमणसज्जताक्रमे जो बाइडेन इत्येतस्य अथ कमला हैरिस इत्येतस्याः च बेंजामिन नेतन्याहू इत्येतेन समं जाता वार्ता। प्रवर्तमानस्थितिमालक्ष्य एतैः विहितः पारस्परिकः संवादः। अथ क्रीडावार्तासु बांग्लादेशं विरुध्य भारतस्य जयक्रमः प्रवर्तमानः। भारतीयदलेन द्वितीये 20-20 स्पर्धाक्रमे 86 धावनाङ्कैः अर्जितः प्रभुत्वपरः जयः। तावत् स्पर्धात्रयस्य शृङ्खलायाम् अग्रत्वं सुनिश्चितं भारतेन। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेन्द्र मोदी एकविंशे भारत आसियान शिखर सम्मेलने अथ एकोनविंशीये पूर्वैशिया शिखर सम्मेलने च सहभागार्थम् अद्य लाओस देशं प्राप्नुयात्। आसियान समूहदेशैः समं भारतस्य मिथः सहयोगमुद्दिश्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः एषा यात्रा अतीव महत्वपूर्णा स्यात् इति मन्यते। ध्येयास्पदं यत् गतासु आसियान समूहपरासु मन्त्रणासु प्रधानमन्त्री नरेन्द्र मोदी सम्पर्काङ्किकीयाधारभूत संरचना वाणिज्यार्थिक सहभागितादिषु विषयेषु बलं प्रकटितवान् आसीत्। तावत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः एषः 10मः आसियान यात्राक्रमः भवेत् इति अवधेयम्। केन्द्रशासित प्रदेशे जम्मू कश्मीर क्षेत्रे नवनिर्वाचितं नेशनल कॉन्फ्रेंस कांग्रेस संयुतिदलं प्रथमं तावत् प्रशासन संघटनमुद्दिश्य मुख्यमन्त्रिणः नामनिर्णयं कुर्यात्। तावत् मुख्यमन्त्रिणः नामनिर्णयात् प्राक् नेशनल कॉन्फ्रेंस इति दलेन अद्य निजविधायकानां मन्त्रणा समाकारिता अस्ति। ततः परं च संयुतिदलमध्ये आयोज्यमाने उपवेशने मुख्यमन्त्रिणः नामनिर्णयेन सममेव अनेकेषु महत्वपूर्णेषु प्रकरणेषु चर्चा भवेत्। तावत् सद्यः समाचरिते जम्मू कश्मीर विधानसभा निर्वाचने प्रचण्ड बहुमतं प्राप्तस्य नेशनल कॉन्फ्रेंस इत्येतस्य दलस्य उपाध्यक्षः उमर अब्दुल्ला इत्येषः मुख्यमन्त्रिपदभारं सम्भालयेत् इति प्रायः नियतः एव। एतदनु जम्मू कश्मीर क्षेत्रे नवप्रशासनस्य शपथग्रहणसमारोहः सम्भवतः शनिवासरे उत वा सोमवासरे भवितुं शक्नोति। जम्मू कश्मीर क्षेत्रे नेशनल कॉन्फ्रेंस इत्येतस्य दलस्य अथ एतेन सम्बद्धायाः संयुतेः बहुमतप्राप्तेः परं प्रशासन संघटनाय प्रयत्नाः आरब्धाः दृश्यन्ते। मुख्यमन्त्रिपदाय तावत् अग्रत्वं भजमानः उमर अब्दुल्ला इत्यसौ जम्मू कश्मीर जनान् प्रति कृतज्ञतां प्रकटितवान्। असौ अवदत् यत् अधुना जनहितविषयाणां समुन्नयनमेव तस्य दायित्वमात्रमस्ति इति। जम्मू कश्मीर के लोगों का, बिलखसूस जम्मू कश्मीर के वोटरों का शुक्रगुजार हूँ कि उन्होंने अपने वोट का इस्तेमाल किया। नेशनल कॉन्फ्रेंस अलायंस को अपनी मेजॉरिटी मिली। अब हमारी जिम्मेदारी शुरू होती है। वोटरों ने अपनी जिम्मेदारी निभाई,
उनकी जिम्मेदारी थी पोलिंग बूथ तक पहुंचना और अपने वोट का इस्तेमाल करना। अब हमारी जिम्मेदारी है कि हम अपने काम के ज़रिए अपने आप को इन वोटों के काबिल और इन वोटों के लायक जो है वो साबित करें। देशस्य प्रथितः उद्योगपतिः 86-वर्षदेशीयः रतन नवल टाटा इत्येषः मुम्बै महानगरे ह्यः निधनमुपगतः। असौ सोमवासरे स्वास्थ्यपरीक्षणार्थं चिकित्सालये प्रवेशितः आसीत्। अवधेयास्पदं यत् सरलस्वभावसंभृतस्य रतन टाटा इत्येतस्य जन्म गतशताब्द्याः 37तमे वर्षे डिसेम्बर् मासस्य 28तमे दिनाङ्के मुम्बैनगरे अभवत्। तावत् रतन टाटा इत्येषः संयुक्तराज्यामेरिकादेशे वास्तुकलायाः अथ अभियान्त्रिक्याः अध्ययनं कृतवान् आसीत्। रतन नवल टाटा इत्येषः निजसेवानिवृत्तिं यावत् टाटा सन्स् इत्येतस्य समूहस्य अध्यक्षः आसीत्। तदीये कार्यकालावधौ समूहस्य राजस्वे ऐतिहासिकी वृद्धिः अपि समङ्कितं गता आसीत्। सेवानिवृत्तेः अनन्तरं रतन टाटा इत्येषः टाटा सन्स्, टाटा इण्डस्ट्रीस्, टाटा मोटर्स्, टाटा स्टील्, टाटा केमिकल्स् इत्यादिभिः अध्यक्षोपाधिभिः सम्मानितः अपि आसीत्। तावत् रतन टाटा इत्येषः भारते अथ विदेशेषु अपि विभिन्नैः सङ्घटनैः अपि संयुतः आसीत्। भारतप्रशासनेन असौ पद्मविभूषणाख्येन पुरस्कारेण सम्मानितः आसीत्। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री अथ अनेके वरिष्ठनेतारः, उद्योगपतयः, अभिनेतारः च तदीयं निधनम् अनुशोचितवन्तः। सर्वेषां मान्यतानुसारं देशस्य उद्योगजगतः प्रसिद्धस्य रत्नेति रतन टाटा इत्येतस्य निधनं नूनं हि अस्ति देशाय अपूरणीया क्षतिः इति। राजकीयसम्मानेन सह तदीयः अन्तिमसंस्कारः तावत् अद्य सायं भवेत्। पार्थिवशरीरस्य दर्शनं तावत् प्रातः 10 वादनात् सायं 4 वादनं यावत् नियतमस्ति। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः अद्य नवदिल्ली स्थिते विज्ञानभवने PhD चैम्बर ऑफ कॉमर्स एंड इंडस्ट्री इत्येतस्य 19-अधिकैकशततमं वार्षिकाधिवेशनं मुख्यातिथित्वेन सम्बोधयेत्। वार्षिकाधिवेशनस्य एतस्य विषयः अस्ति 47-अधिक-20सहस्रतमं विकसितभारतम् उन्नतिशिखरं प्रति अग्रेसरम् इति। एतस्मिन् अधिवेशने उद्योगजगतः प्रायः 1,500 व्यवसायिनः, कोशसम्बद्धाः प्रतिनिधयः, अधिवक्तारः अन्ये च सहभागितां समाचरेयुः। हरियाणाराज्ये निर्वाचनपरस्य विजयस्य उत्सवः तावत् महाराष्ट्रराज्ये अपि दृष्टिं गतः, यत्र भाजपा इत्येतस्य दलस्य कार्यकर्तारः मृदङ्गादिवाद्यैः सह नृत्योत्सवं समाचरितवन्तः। ध्यातव्यमेतत् यत् अचिरादेव महाराष्ट्रराज्ये अपि विधानसभानिर्वाचनं जायेत। अतः एतेन विजयसुखेन भाजपा इत्येतदर्थम् अभिनवा शक्तिः समवाप्ता अस्ति। तावत् हरियाणा जम्मूकश्मीर विधानसभयोः स्वदलस्य सम्यक् प्रदर्शनम् आश्रित्य महाराष्ट्रोपमुख्यमन्त्री देवेन्द्र फडणवीसः अपि प्रसन्नतां प्रकटितवान्। असौ उक्तवान् यत् हरियाणाराज्ये भाजपा इत्येतस्य विजयाय प्रधानमन्त्रिणः नरेन्द्रमोदिनः अभिनन्दनमस्तु। असौ सहैव जम्मूकश्मीर विधानसभानिर्वाचनस्य परिणामम् आलक्ष्य उक्तवान् यत् तत्र वस्तुतः लोकतन्त्रं विजयम् अवाप्तवत् इति। भाजपा इत्येतस्य दलस्य नेता अनिल विज इत्यसौ कांग्रेस दलम् आक्षिप्तवान् यत् दलम् एतद् अधुना अपि निर्वाचनगतान् परिणामान् न सर्वतोभावेन स्वीकर्तुं सामर्थ्यं समर्जितवदस्ति इति। तेन उक्तं यत् कांग्रेसदलीयाः वस्तुतः विचित्राः, यतः स्वीयपक्षे परिणामे समागते ते एकत्र वैद्युत मतदानाङ्कनयन्त्रे न आक्षिपन्ति, परं यदा परिणामाः तदनुकूलाः न अवाप्यन्ते तदा ते सत्वरं वैद्युत मतदानाङ्कनयन्त्रे एव अधिक्षिपन्ति इति धिगास्पदम्। अनिल विज इत्यसौ तु कांग्रेसदलीयान् परामृष्टवान् यत् ते सकलमपि जनमतं सर्वथा सश्रद्धं स्वीकुर्युः इति। हरियाणा जम्मूकश्मीर विधानसभा निर्वाचनपरं परिणामविषयमभिलक्ष्य आप इत्येतस्य दलस्य नेत्री प्रियंका कक्कड़ इत्यसौ उक्तवती यत् यदि हरियाणाराज्ये कांग्रेसदलम् आप इत्येतेन दलेन सह संयुतिम् अकरिष्यत् तर्हि परिणामः अपि भिन्नः अभविष्यत् इति। प्रियंका इत्येतया कांग्रेसदलम् अधिक्षिप्तं यत् अतिविश्वासयुक्तं सत् कांग्रेसदलं हरियाणाराज्ये स्वस्मिन्नेव कुठाराघातं विहितवत्। तावत् आप इत्येतस्य दलस्य नेत्री स्पष्टतः उक्तवती यत् तदीयं दलं दिल्ल्यां तु विना अन्यद्दलसाहाय्यमेव विधानसभा निर्वाचनसङ्गरे अवतरेत् इति।
कांग्रेस दलीय नेतुः राहुल गान्धेः भारतीय नागरिकतायाः निरसनार्थं विहिता याचिका दिल्ल्युच्चन्यायालयेन नवम्बर मासस्य 6 दिनाङ्कं यावत् वादश्रवणाय स्थगिता अस्ति। उच्चन्यायालयेन याचिकाकर्तुः सुब्रह्मण्यं स्वामिनः आग्रहपुरस्सरं वादश्रवणं स्थगितं। यतः वादश्रवणक्रमे दिल्ल्युच्चन्यायालयः याचिकाकर्तारं सुब्रह्मण्यं स्वामिनमपि निर्दिष्टवान् यत् असौ इलाहाबादोच्चन्यायालये लम्बितायाः याचिकायाः विषये इलाहाबादोच्चन्यायालयस्य आदेशान् अपि एतस्मिन्नेव प्रकरणे प्रस्तुयात् इति। वस्तुतः राहुल गान्धी ब्रिटेन देशस्य प्रशासनसमक्षम् आत्मानं तत्रत्य नागरिकं घोषितवान् आसीत् यत् भारतीय संविधानस्य नागरिकताविधानस्य सर्वथा उल्लङ्घनमस्ति। एतदेवाधृत्य सुब्रह्मण्यं स्वामिना 19-2000 ऑगस्ट मासस्य 6 दिनाङ्के एव गृहमन्त्रालयं प्रति राहुल गान्धेः भारतीय नागरिकतायाः निरसनार्थम् आग्रहः कृतः आसीत्। RBI इत्येतेन निक्षेपमित्यां न कथमपि परिवर्तनं कृतम्। एवं निक्षेपमितिः अधुना अपि प्रतिशतं 6.5 इत्येतस्मिन् स्तरे एव सुस्थिरायिता अस्ति। विगत नवसत्रेषु आर्थिकसमृद्ध्या सह महार्घतायाः नियन्त्रणाय अपि प्रयत्नं निक्षेपमितिः समानस्तरे एव आसीत्। तावद् अनारतं दशमे सत्रे अपि निक्षेपमित्यां न परिवर्तनं जातम् इति अवधातव्यतथ्यम्। इस्रायेल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू इत्येषः संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिना जो बाइडेन इत्येतेन अथ कमला हैरिस इत्येतया समं च दूरभाषं विहितवान्। अत्रान्तरे ईरानदेशस्य इस्रायेलदेशं विरुध्य कृतस्य आक्रमणस्य अनन्तरम् उत्पन्ना स्थितिः चर्चितं गता। भारत बांग्लादेशयोः मध्ये जायमानायाः क्रिकेट क्रीडायाः 20-20 शृङ्खलायाः द्वितीयस्पर्धायां ह्यः नवदिल्ल्यां भारतीयेन दलेन बांग्लादेशदलं 86 धावनाङ्कैः पराजितं। दिल्ल्याः अरुण जेटली अन्ताराष्ट्रियक्रीडाङ्गणे पूर्वं वेल्लकेन क्रीडता भारतीयदलेन विशेषतः नीतीश कुमार रेड्डी इत्येतस्य क्षिप्रतरैः 74 धावनाङ्कैः अथ रिङ्कु सिंह इत्येतस्य तीव्रतरैः 53 धावनाङ्कैः सह 21-200 धावनाङ्काः समर्जिताः। ततः शृङ्खलायां समत्वप्राप्तेः उद्देश्येन सह बांग्लादेशदलं पूर्वतः एव आपीडे दृष्टिगतं जातम्। अन्ततः च भारतीयकन्दुकक्षेपकाणाम् अपि भद्रप्रदर्शनसाहाय्येन भारतं 86 धावनाङ्कैः विजयम् अवाप्य त्रिस्पर्धान्वितां शृङ्खलाम् अपि अजेयवर्धनेन सह स्वायत्तीकृतवत्। स्पर्धाक्रीडकः तावत् 74 धावनाङ्कार्जकः विरोधिक्रीडकद्वय बहिष्कर्ता च नीतीश कुमार रेड्डी इत्यसौ प्रख्यापितं गतः। क्रिकेट क्रीडायाः 20-20 प्रारूपसमन्वितायां महिलावर्गीय विश्वचषक प्रतियोगितायां ह्यः भारतीयेन दलेन श्रीलङ्कादलं 82 धावनाङ्कैः पराभूतम्। आदौ वेल्लकेन क्रीडता भारतीयमहिलादलेन 72 धावनाङ्काः समर्जिताः। यदि ये प्रत्युत्तरे श्रीलङ्कादलं भारतीयमहिलाकन्दुकक्षेपकाणां विरुद्धं केवलान् 90 धावनाङ्कान् एव निर्मातुं शक्तवत्। एवं 20-20 प्रारूपसमन्वितायां महिलावर्गीय विश्वचषक प्रतियोगितायां भारतीयेन दलेन स्पर्धात्रये जाते स्वकीयः द्वितीयः जयः समुपार्जितः। स्पर्धाक्रीडिका तावत् दलनायिका हरमनप्रीत कौर इत्येतया स्वीयतीव्रतरैः 52 धावनाङ्कैः चिता जाता। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।